विध्यर्थनिरूपणम् इति विषयं विचारयामः। विध्यर्थो नाम कः? यजेत, दद्यात्, जुहुयात् इति वैदिक क्रियापदेषु यः विधिलिङ् प्रयुज्यते तस्य कः अर्थः? तथैव गच्छेत्, तिष्ठेत्, भुञ्जीत इत्यादौ यः लिङ् प्रयुज्यते लोके तस्य कः अर्थः? उभयत्रापि अर्थः एक एव भवितुम् अर्हति। तथापि कः अर्थः भवितुम् अर्हति इति विचारः। लोके आचार्यः गाम् आनयेत् इति वदति, अन्यः गाम् आनयति। तर्हि लिङ्गः कः अर्थः इति चेत् यस्य अर्थस्य ज्ञानेन सः अन्यः प्रवर्तते स एव लिङ्गर्थः। प्रवृत्तिजनक ज्ञान विषयः लिङ्गर्थः इति उच्यते। कस्य ज्ञानेन प्रवृत्तिर्भवति इति पुनः विचारः। लिङ्गः लिङ्गर्थे लोट् अत्र पुनः उच्यते। वाक्यं किञ्चित् समीकृत्य लिङ् द्विविधः वर्तते, विधिलिङ् आशीर्लिङ् इति। विधिलिङ्गः अर्थः विधिः। विधिर्नाम प्रवर्तक ज्ञान विषयः। तस्मिन्नेव अर्थे विध्यर्थे लोट् प्रत्ययोपि भवति। एवञ्च विधिलिङ्गः लोटो वा अर्थः विधिः भवति। विधिर्नाम प्रवर्तक ज्ञान विषयः। सः कः इति चेत् तत्र बहूनि मतानि सन्ति। एतेषां मतानां परिचयः एव अद्य अस्माभिः क्रियते। प्रथमं मतं तन्त्रवार्तिकस्य व्याख्याता भट्टसोमेश्वरः, तस्य ग्रन्थः न्यायसुधा इति। तस्मिन् ग्रन्थे प्रवर्तना विध्यर्थः इत्युक्तम्। प्रवर्तना नाम प्रवृत्त्यनुकूल व्यापारः। न कळञ्जं भक्षयेत् इति निषेधस्थले लिङ्गः निवर्तना अर्थः। निवृत्त्यनुकूल व्यापारः अर्थः। प्रवर्तनां ज्ञात्वा जनः प्रवर्तते, निवर्तनां ज्ञात्वा जनः निवर्तते। प्रवर्तनया चिकीर्षा जायते, ततः प्रवृत्तिर्जायते। निवर्तनया द्वेषो जायते, ततः निवर्तते। प्रवर्तनया चिकीर्षा कथं जायते इति चेत् तत्र न्यायसुधा कारस्य मतम् अनुसरन्तः खण्डदेवाचार्याः प्रवर्तनया इष्टसाधनत्वम् अनिमीयते इति वदन्ति। यजेत स्वर्गकामः इति वाक्यं श्रूयते।
लिंग प्रत्ययेन प्रवर्तनायाः ज्ञानं भवति। प्रवर्तनायाः ज्ञानं भवति चेत् तदनन्तरं यागस्य इष्टसाधनत्वम् अनुमीयते। कथं? यागः इष्टसाधनम् अयमत्र प्रवर्ततामित्याकारक आप्तेच्छा विषय कृति विषयत्वात् पाकादिवत् इति अत्र अनुमानं कर्तव्यम्। यत्र यत्र अयमत्र प्रवर्ततामित्याकारक आप्तेच्छा विषय कृति विषयत्वम् अस्ति तत्र तत्र इष्टसाधनत्वम् अस्ति इति अनुमातव्यम्। आप्तेच्छा लोके तावत् आचार्यादेः आप्तस्य इच्छा। वेदस्य अपौरुषेयत्वात् तत्र आप्तेच्छा कथं वक्तुं शक्यते इति चेत् वेदः एव आप्तः। आप्तेच्छा पदेन इच्छा समानजातीया शाब्दी भावना स्वीक्रियते। इदं सर्वं भाट्टरहस्ये विचारितम्। वैदिक वाक्यस्य लोके वर्तमानस्य पुरुषस्य च साधारण्येन आप्तत्व परिष्कारोपि कृतः खण्डदेवाचार्यैः प्रतारणादि अजन्य हिताहितोपदेश कर्तृत्वे सति तद्भिन्न उपदेश अकर्तृत्वम् आप्तत्वम् इति। निषेधस्थले कळञ्जभक्षणम् अनिष्टसाधनं निवर्तन विषयत्वात् इति अनुमानं स्वीक्रियते। एवं अनिष्टसाधनत्व अनुमितिः भवति चेत् प्रवृत्त्यभावः भवति। तत्र प्रवृत्त्यभावः एव निवृत्तिः इति स्वीक्रियते। अनिष्टसाधनत्व अनुमित्य प्रवृत्तिसामग्र्याः विघटनं भवति। अनिष्टसाधनत्व अनुमितिः नाम कळञ्जभक्षणस्थले बलवदनिष्ट अनुबन्धित्व अनुमितिः इति स्वीक्रियताम्। बलवदनिष्ट अनुबन्धित्व ज्ञाने सति बलवद अनिष्ट अनुबन्धित्व ज्ञानाभाव घटित सामग्र्याः विघटनं भवति। तत्र निवर्तनायाः प्रवृत्तौ स्वविषयक ज्ञानजन्य अनुमिति जन्य स्वकारणतावच्छेदिकीभूत अभाव कालीन अभाव प्रतियोगित्व संबंधेन अन्वयः इत्युक्तम्। अयम् आशयः प्रवृत्त्यभावस्य प्रतियोगिनी प्रवृत्तिः अभाव कारणं संबंध नाशः। अयं संबंध नाशः स्वरूप संबंध नाशः सच बलवदनिष्ठ अनुबंधित्व अनुमित्या भवति। पुनः उच्यते निवर्तनया बलवदनिष्ठ अनुबंधित्व अनुमितिः भवति।
बलवदनिष्ठ अनुबंधित्व ज्ञाने जाते प्रवृत्ति सामग्री विघटनं भवति। प्रवृत्ति सामग्र्यां बलवदनिष्ठ अनुबंधित्व ज्ञानाभावः वर्तते। बलवदनिष्ठ अनुबंधित्व ज्ञाने सति बलवदनिष्ठ अनुबंधित्व ज्ञानाभाव घटित सामग्री विघटिता भवति। तया सामग्र्या विघटितया प्रवृत्तिस्तु न भवितुमर्हति। एवञ्च प्रवृत्ति सामग्री विघटन द्वारा प्रवृत्त्यभावः अनया अनिमित्या संपाद्यते इति रीतिं ते आश्रयन्ते खण्डदेवाचार्याः। बलवदनिष्ठ अनुबंधित्व अनिमितिः भवति चेत् प्रवृत्ति सामग्री विघटनं कथं भवति इति चेत् तत्र उच्यते बलवदनिष्ठ अनुबंधित्व ज्ञानाभावः यद्यपि नित्यः परन्तु तस्य अभावस्य यः स्वरूपसम्बन्धः सः स्वरूपसम्बन्धः अत्र नष्टो भवति इति स्वीक्रियते। तादृश अनुमितिजन्यः यः स्वरूपसम्बन्धनाशः तादृश नाशकालीन अभाव पदेन प्रवृत्त्यभावः एव स्वीकर्तुं शक्यते। नाम बलवदनिष्ठ अनुबंधित्व ज्ञानाभावः न नाश्यते। बलवदनिष्ठ अनुबंधित्व ज्ञानाभाव संबंधः नाश्यते। तन्नाशकालीन अभाव प्रतियोगित्वं प्रवृत्तौ निवर्तनायाः संबंधः इति अत्र फलति। स्वं निवर्तन स्वविषयक ज्ञानं निवर्तना ज्ञानं तज्जन्य अनिमितिः बलवदनिष्ठ अनुबंधित्व अनिमितिः तादृश अनिमितिजन्य नाशः बलवदनिष्ठ अनुबंधित्व ज्ञानाभाव संबंध नाशः तादृश नाशकालीन अभावः प्रवृत्त्यभावः तत्प्रतियोगित्वं प्रवृत्तौ अस्तीति संबंध समन्वयः कर्तव्यः। एवं रीत्या विध्यर्थ वर्णनं खण्डदेवाचार्यैः कृतं। तेषां मते कश्चन विशेषः विधिस्थले सर्वत्र इष्टसाधनत्वं नानुमीयते। कदाचित् इष्टसाधनत्वम् अनुमीयते, कदाचित् दोषाभावः अनुमीयते। विवाहार्थम् अनृतं वदेदित्यत्र दोषाभावः अनुमीयते। अतिरात्रे षोडशिनं गृह्णाति नातिरात्रे षोडशिनं गृह्णाति इति विहितप्रतिषेधस्थले नातिरात्रे षोडशिनं गृह्णाति इत्यत्र अतिरात्रे षोडशि ग्रहणम् अनिष्ट साधनम् इति अनुमितिः न स्वीक्रियते। तत्र एतदभावेपि इतराङ्गैः कर्तुमहोपकारः भविष्यति इति अनुमीयते। एवं रीत्या
तत्र तत्र द्रष्टव्यं भवति। अयं प्रवर्तन विध्यर्थपक्षः इति उच्यते। नैयायिकानां मते उदयनाचार्याः आप्तेच्छा विध्यर्थः इति आहुः। तेषां पक्षोपि एतादृशः एव। तैः प्रवर्तना यद्यपि नोक्तः तथापि वेदस्य पौरुषेयत्वं तैः अंगीक्रियते इति वेदस्थलेपि भगवतः आज्ञारूपा इच्छा विध्यर्थः, लोकस्थले आचार्यादेः आप्तस्य इच्छा विध्यर्थः भवति इति स्थितिः। प्रवृत्ति कृतिरेवात्र सा च इच्छातः यतश्च सा इति तेषां वाक्यं वर्तते न्यायकुसुमाञ्जलौ। विस्तरेण ते आप्तेच्छा विध्यर्थः इति लिखन्ति। तथा लिखन्तः ते वेदस्य पौरुषेयत्वमपि समर्थयन्ते। इतः परम् अन्यं पक्षं पश्यामः। विधि निमंत्रणामंत्रणाधीष्ट संप्रश्न प्रार्थनेषु लिंग इति पाणिनीयं सूत्रं। विधि निमंत्रणामंत्रणाधीष्ट संप्रश्न प्रार्थनेषु इत्यत्र व्याख्यातारः विधि प्रेरणम् इति लिखन्ति। अन्येषु अर्थेष्वपि लिंग भवति। तत् सर्वैरपि इष्यते दार्शनिकैः। इदानीं प्रथमः विधिशब्दः वर्तते, तदर्थविषये एव विचारः अस्माभिः क्रियते। मीमांसकाः मंडनमिश्राः इष्टसाधनत्वं विध्यर्थः इति ब्रुवन्तः प्रवर्तनात्वेन इष्टसाधनत्वं विध्यर्थः इति वदन्ति। पुंसां नेष्टाभ्युपायत्वात् क्रियासु अन्यः प्रवर्तकः, इष्ट अभ्युपायत्वात् इष्ट साधनत्वाद् अन्यः क्रियासु प्रवर्तकः न, नाम इष्ट साधनत्वमेव प्रवर्तकम्। इष्ट साधनता ज्ञानादेव प्रवृत्तिर्भवति इति तेषाम् आशयः। तत्र प्रश्नः, इष्ट साधनत्वमेव यदि विध्यर्थः तर्हि संध्यावंदनं तव इष्ट साधनं तस्मात् तत् कुरु इति सह प्रयोगः अनुपपन्नः। इष्ट साधनत्वं पूर्ववाक्येनैव प्रवृत्तं चेत् संध्यावंदनस्य इष्ट साधनत्वादेव तस्य इष्ट साधनत्वं कथं वक्तुं शक्यते इति प्रष्टुः आशयः। तत्र उच्यते संध्यावंदनं कर्तव्यम् इष्ट साधनत्वात् इत्यनुमानं स्वीक्रियते तद्वाक्यात्, अथवा तस्मात् तत् कुरु इत्यस्ति। कुरु इति लोट् प्रयोगः। संध्यावंदन कृतेः इष्टसाधनत्वं संध्यावंदनस्य इष्टसाधनत्वात् साध्यते इत्युक्तौ दोषः नास्ति। वस्तुतः
इष्टसाधनत्वं सन्ध्यावन्दनस्य इष्टसाधनत्वत्वेन पूर्ववाक्यात् प्रमितम्। संध्यावंदनं तस्मात् कुरु इत्यत्र तु संध्यावंदनस्य इष्टसाधनत्वं प्रवर्तनात्वेन ज्ञापितम्। तथा च किमायाति प्रवर्तनात्वेन रूपेण इष्टसाधनत्वं विध्यर्थः इति मंडनमिश्राणां मतम्। प्रवृत्ति हेतु धर्मञ्च प्रवदन्ति प्रवर्तनाम् इति ते वदन्ति। एवञ्च प्रवर्तनात्वेन रूपेण इष्टसाधनत्वं विध्यर्थ इति मंडनमिश्राः पार्थसारथिमिश्राश्च इमं पक्षं न्यायरत्नमालायाम् अनुवदन्ति। तेषामपि अयं पक्षः भवति। अन्यः अपि पक्षः वर्तते। पार्थसारथिमिश्राणां पक्षः अभिधा भावनामाहुः अन्यामेव लिङ्गादयः इति वार्तिकम् आश्रित्य पार्थसारथिमिश्राः एवं वदन्ति। लिङ्गादयः अन्यामेव अभिधा भावनामाहुः। अभिधा भावना नाम आख्यातस्य अर्थः अर्थभावना कृतिः तदर्थ बोधनानुकूलः यः व्यापारः आख्याते वर्तते सः व्यापारः अभिधा। ताम् एव अभिधां प्रवर्तनात्वेन रूपेण विध्यर्थम् आहुः इत्यर्थः। अर्थभावना बोधनानुकूलः यः व्यापारः आख्याताख्य शब्दनिष्ठः स एव व्यापारः प्रवर्तनात्वेन रूपेण विध्यर्थः इति। अभिधा भावनाम् इति किमर्थम् उक्तम् इति चेत् तत्र आर्थी भावना शाब्दी भावना इति भावनाद्वयम् अभिधाख्या शाब्दी भावना इत्यर्थः। शाब्दी भावनैव विध्यर्थः मीमांसकानां मते। शब्दनिष्ठा भावना शाब्दी भावना। लोके हि इयं भावना प्रेरणा रूपा पुरुषनिष्ठा वेदे पुरुषाभावात् शब्दनिष्ठा इति न्यायसुधाकार मते अस्माभिरुक्तम्। इयमेव भावना शाब्दी भावना का इति चेत् अर्थभावना अभिधानानुकूल व्यापारः एव प्रवर्तनात्वेन रूपेण विध्यर्थः इति पार्थसारथिमिश्राः वदन्ति। तत्र लाघवं ते अभिप्रयन्ति। नूतनः कश्चन पदार्थः न कल्पितः। अभिधा तु सिद्धैव अर्थभावना बोधनार्थं तस्याः एव प्रवर्तनात्वेन रूपेण विध्यर्थत्वं स्वीक्रियते। इदं मतमपि प्रसिद्धं मतमस्ति। एवं मीमांसकमतानि प्रतिपादितानि। वैयाकरणानां मतमपि विधिप्रेरणम् इति प्रसिद्धं वर्तते। इतः परं नैयायिकानां मतं पश्यामः।
नैयायिकानां मध्येपि केचन इष्टसाधनत्वं विध्यर्थः इति वदन्ति। केवलम् इष्टसाधनत्वमेव विध्यर्थः इति तेषां मतं। तन्मतं कथञ्चित् अन्यैः साधयितुं शक्यते। इष्टसाधनत्वं विध्यर्थश्चेत् चंद्रमंडल आनयनादौ इष्टसाधने कुतः न प्रवृत्तिः इति चेत् कृति असाध्यता ज्ञानं प्रतिबंधकम्। कृति असाध्यता ज्ञानं प्रतिबंधकम्। अतः चंद्रमंडल आनयनम् इष्टसाधनमिति अयं जानानः अपि न प्रवर्तते। कळञ्जभक्षणे कुतः न प्रवर्तते? कळञ्जभक्षणं तृप्तिसाधनम् एव, इष्टसाधनमेव इति चेत् तत्र उच्यते कळञ्जभक्षणे यद्यपि कृतिसाध्यत्वं ज्ञातं, यद्यपि च इष्टसाधनत्वं ज्ञातं, तथापि बलवदनिष्ट अनुबंधित्वम् अपि ज्ञातं। तृप्तिः यद्यपि इष्टं फलं, तदपेक्षया बलवत् अनिष्टं नरकादिकं भवति इति जानानः पुरुषः बलवदनिष्ट जनकम् इदं कळञ्जभक्षणम् इति बलवदनिष्ट अनुबन्धित्व ज्ञानस्य प्रतिबन्धकस्य सत्वात् न प्रवर्तते इति तेषाम् आशयः। इष्टसाधनत्वमात्रं विध्यर्थः इति पक्षः श्रीमद्भिः व्यासतीर्थैः प्रतिपादितः तर्कताण्डवे। खण्डदेवाचार्याः अपि कृतिसाध्यत्वं न विध्यर्थः, यजेत इत्यत्र यागानुकूला कृतिः इति ज्ञायते, तुल्यवित्तिवेद्यतया कृति जन्यत्वरूप कृतिसाध्यत्वं यागे ज्ञायते एव। किमर्थं कृतिसाध्यत्वम् अर्थः इति वक्तव्यम् इति पृच्छते। परन्तु खण्डदेवाचार्येण यत् पृष्टं तत्र अनुपत्तिः वर्तते। न हि कृतिजन्यत्वमात्रं कृतिसाध्यत्वम्, अपितु कृत्यधीनसिद्धिकत्वं। तत् कृत्यधीनसिद्धिकत्वं नाम कृत्यधीन उत्पत्तिकत्वमेव किल। तदेव किल कृतिजन्यत्वम् इति न प्रष्टव्यम्। तत्र भविष्यति काले कृत्या साधयानि इति इच्छया जन्यत्वं यत् अस्ति तदेव कृतिजन्यत्वं। केवलं कृत्यधीन उत्पत्तिकत्वं कृतिजन्यत्वं न इत्यादिकं तत्र तत्र उक्तमस्ति। एवञ्च कृतिसाध्यत्वं यद् उच्यते विध्यर्थः इति, तत् यजेत इत्यत्र यागस्य आख्यातार्थकृतौ अन्वयेन सिद्धं न भवति इति। इतः परं वयं नवीननैयायिकानां मतम् अथ च प्राभाकराणां मतं पश्यामः। नवीननैयायिकाः गङ्गेशोपाध्यायः इष्टसाधनत्वे कृतिसाध्यत्वे
बलवदनिष्ठ अननुबन्धित्वे च त्रिषु लिंगः शक्तिः इति वदन्ति। यजेत स्वर्गकामः इत्यत्र यागः इष्टसाधनं बलवदनिष्ठ अननुबन्धी कृतिसाध्यः इति लिंगर्थ अन्वयेन ज्ञायते। बलवदनिष्ठ अननुबन्धीष्ट साधनत्व विशिष्ट कृतिसाध्यत्व आश्रय यागानुकूल कृतिः यजेत इत्यत्र बोध्यते इति तेषाम् आशयः। इष्टसाधनत्वमात्रं विध्यर्थश्चेत् तृप्तिकामः कळञ्जं भक्षयेत् इति वाक्यं प्रमाणं स्यात्। कळञ्ज भक्षणे तृप्तिरूप इष्टसाधनत्वस्य सत्वात् कृतिसाध्यत्वमात्रम् इष्टसाधनत्वसहितं वा यदि विध्यर्थः तदा मधुविषसंपृक्त अन्नभोजने प्रवृत्ति स्यात्। मधुविषसंपृक्त अन्नभोजनं हि इष्टसाधनं तात्कालिक तृप्तिसाधनं कृतिसाध्यञ्च, परन्तु बलवदनिष्ठ अनुबन्धीति कृत्वा बलवदनिष्ठ अनुबन्धित्व ज्ञानम् अस्ति चेत् बलवदनिष्ठ अननुबन्धित्व ज्ञानं तत्र नास्ति इति जनाः न प्रवर्तन्ते। एवञ्च एतत् तृतीयं विध्यर्थः इति गङ्गेशोपाध्यायानाम् अभिप्रायः। अत्र किञ्चित् विचार्यते। स्वर्गकामः यजेत इत्यत्र कथं वाक्यार्थबोधः? इदं विधिवाक्यम्, अत्र वाक्यार्थबोधः कथं भवितुमर्हति इति। स्वर्गकामः इष्टसाधनीभूत यागानुकूलकृतिमान् इति बोधः नेष्टः। सामान्यतः इष्टसाधनीभूत यागानुकूलकृतिमान् स्वर्गकामः इति वाक्यार्थः यद्यपि अबाधितः, परन्तु स्वर्गकामो यजेत इति वाक्यश्रवणेन यागस्य स्वर्गसाधनत्वमेव प्रतीयते, न तु यागस्य इष्टसामान्यसाधनत्वं प्रतीयते। विशेषरूपेण स्वर्गत्वावच्छिन्न साधनत्वमेव प्रतीयते इति कृत्वा स्वर्गकामो यजेत इत्यत्र स्वर्गसाधनत्वम् एव विध्यर्थः इति वक्तव्यं। परन्तु तत्र काचित् अनुपत्तिर्भवति। स्वर्गसाधनत्वं विध्यर्थः इति वक्तुं न शक्यते। कुतः? लिंगः स्वर्गकामो यजेत इत्यत्र स्वर्गसाधनत्वे शक्तिः। ओदनकामः पचेदित्यत्र ओदनसाधनत्वे शक्तिः। आरोग्यकामः भेषजपानं कुर्यादित्यत्र आरोग्यसाधनत्वे शक्तिः। एवं लिंगः अनंत शक्ति कल्पना भविष्यति। अतः लिंगः स्वर्ग साधनत्वे शक्तिः इति कथं वक्तुं शक्यते इति चेत् तत्र गदाधर भट्टाचार्याः वदन्ति सत्यम् अयम् उचितः प्रश्नः। तदर्थं किं कर्तव्यम्? इष्टसाधनत्वं
इति यः विध्यर्थः तस्य स्वर्गकामः इत्यत्र यः स्वर्गः अर्थः वर्तते तस्य च परस्परम् अन्वयः वक्तव्यः। स्वर्गाभिन्न इष्टसाधने साधने भूत यागानुकूलकृतिमान् इति। तर्हि स्वर्गकामः इत्यत्र कथम् अर्थप्रतिपत्तिः इति चेत् स्वर्गपदार्थः द्विधा भासते। स्वर्गाभिन्न इष्टसाधनीभूत यागानुकूलकृतिमान् स्वर्गकामः इति। तत् सर्वथा युक्तं। स्वर्गकाम इति पदप्रयोगे सति तद् एकदेशस्य स्वर्गपदस्य द्विधा स्वर्गबोधकत्वम् अनुपन्नं। सकृदुच्चरितशब्दः सकृदेव अर्थं गमयति इति न्यायात् अनन्तरं स्वर्गकामः इत्यत्र पदार्थैकदेशस्य स्वर्गस्य इष्टसाधनत्वरूपपदार्थैकदेशे इष्टे अन्वयः अभेदेन एकदेशान्वयस्य पदार्थः पदार्थेन अन्वेति न तु पदार्थैकदेशेन इति न्यायविरुद्धत्वेन अनौचित्यात् तर्हि किं कर्तव्यम् इति चेत् लिङ्गः सामूहिव्याहृत कामना विषयतावच्छेदकत्वोपलक्षित धर्मावच्छिन्न साधनत्वे शक्तिः इति वक्तव्यम्। सामूहिव्याहृत कामना नाम स्वर्गकामना इति तु सामूहिव्याहृत कामना स्वर्गकामः इत्यस्ति। स्वर्गकामो नाम स्वर्गविषयककामनावान् इत्यर्थः। सामूहिव्याहृतकामना स्वर्गविषयककामना कामना विषयः स्वर्गः विषयतावच्छेदकं स्वर्गत्वं तादृशविषयतावच्छेदकत्व उपलक्षितधर्मः स्वर्गत्वरूपधर्मः तदवच्छिन्न साधनत्वे शक्तिः स च धर्मः तत्र तत्र ओदनत्व सुखत्व आरोग्यत्वादिः भिन्न एव। तथापि सामूहिव्याहृत कामना विषयतावच्छेदकत्व रूप उपलक्षणेन स्वर्गत्वादिः अनुगतीकृतः वर्तते इति कृत्वा शक्त्यानन्त्यं नास्ति। कामनायाः सामूहिव्याहृतत्वं कथं भवति पदस्यैव इति चेत् सामूहिव्याहृतपदोपस्थापितकामना इति वा उच्यताम्। सामूहिव्याहृतपदोपस्थापितकामना विषयतावच्छेदकत्वोपलक्षित धर्मावच्छिन्न साधनत्वे शक्तिः इति गदाधरभट्टाचार्यः तत्र अवादिषु तत्र महान् विचारः तैः कृतः वर्तते। केचन अन्यथापि वदन्ति लिङ्गर्थः साधनत्वमात्रमेव। स्वर्गकामो यजेत इत्यत्र स्वर्गकाम इत्यत्र स्वर्गकामपदस्य स्वर्गे लक्षणं प्रथमा विभक्तिः तत्र दृश्यते। प्रथमा विभक्तेः षष्ठ्यर्थे लक्षणं स्वर्गस्य इति लभ्यते तत्र। तस्य तावत् षष्ठ्यर्थस्य निरूपितत्वरूपस्य विध्यर्थे साधनत्वे अन्वयः इति वदन्ति। तत्र प्रसिद्धा अनुपत्तिः विभक्तौ न लक्षणा इति अनुपपत्तिः भवति। आहुश्च वार्तिककाराः सुपां कर्मादयोऽप्यर्थाः
संख्या चैव तथा तिङा प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति। परन्तु इदं वार्तिकं विभक्तौ लक्षणां सर्वथा न निषेधति। विभक्त्यर्थयोर्मध्ये एव अयं नियमः अन्यः अर्थः अनेन न निवार्यते इति यदि उच्यते तथापि इयं कल्पना असमीचीना। अपि च स्वर्गकामो यजेत इत्यत्र प्रथमान्तपदप्रयोगे सति प्रथमान्तार्थमुख्यविशेष्यकः शाब्दबोधः एव वर्णनीयः। नैयायिकमते असति बाधके सर्वत्र प्रथमान्तमुख्यविशेष्यक बोधः एव स्वीकर्तव्यः इति। एवञ्च स्वर्गकामः यजेत इत्यत्र गदाधरभट्टाचार्यैः वर्णितः पक्षः एव उचितः भवति। अत्र बलवदनिष्ठ अननुबन्धित्वं नाम इष्टोत्पत्तिनान्तरीयक दुःखाधिकदुःख अजनकत्वं बलवद्वेष विषय अनिष्ट असाधकत्वम् इति वा स्वीक्रियते। अत्र बलवदनिष्ठ अननुबन्धित्वम् इत्यस्य विवरणं खण्डदेवाचार्यैः एवं कृतमस्ति। अनिष्ट इत्यस्य द्विष्ट इत्यर्थः, द्वेषविषयः इत्यर्थः। बलवदनिष्ठ अननुबन्धित्व ज्ञानेन प्रवृत्तिः भवति। कळञ्जभक्षणेऽपि कदाचित् बलवदनिष्ठ अननुबन्धित्व ज्ञानेन प्रवृत्तिर्भवति, अगम्यागमनेऽपि प्रवृत्तिर्भवति। कथम् इति चेत् बलवत् अनिष्ट अननुबन्धित्वम् इति उच्यते, बलवत् द्वेष विषय इति उच्यते। यस्य पुरुषस्य कळञ्जभक्षणजन्य फले बलवान् द्वेषः नास्ति सः पुरुषः प्रवर्तते एव। तस्य प्राचीन पापवशेन कळञ्जभक्षणजन्ये फले नरकादौ द्वेषः बलवान् नास्ति। द्वेषे बलवत्वञ्च उत्कटत्वम्, उत्कटत्वञ्च जातिविशेषः प्रवृत्त्यैक उन्नेयः। एवञ्च बलवद्वेष विषय फल असाधकत्व ज्ञानं यस्य पुरुषस्य कळञ्जभक्षण विषये भवति सः कळञ्जभक्षणे प्रवर्तते एव। तथा च बलवदनिष्ठ अननुबन्धित्व ज्ञानं प्रवर्तकम् इति उच्यते चेत् इदञ्च बलवदनिष्ठ अननुबन्धित्वं कादाचित्कं भवति इति खण्डदेवाचार्याणाम् आशयः। कस्मिंश्चिदेव पदार्थे कदाचित् बलवदनिष्ठ अनुबन्धित्व ज्ञानं, कदाचित् बलवद अनिष्ट अनुबन्धित्व ज्ञानञ्च भवति इति कृत्वा एकस्मिन्नेव वस्तुनि इमौ धर्मौ कादाचित्कौ इति तैः उपपादितं। ते च बलवदनिष्ठ अनुबन्धित्व ज्ञानाभावः प्रतिबन्धकः, बलवदनिष्ठ अननुबन्धित्व ज्ञानं न कारणं गौरवादिति वदन्ति। गङ्गेशोपाध्यायास्तु बलवदनिष्ठ अननुबन्धित्व ज्ञाने सत्येव जनाः प्रवर्तन्ते, बलवदनिष्ठ अनुबन्धित्व ज्ञानाभाव मात्रेण प्रवृत्तिः न भवति। एवं चेत् सर्वत्र
ज्ञानाभावेनैव प्रवृत्तिः भवतु इति आक्षेपः भवितुमर्हति। कृत्यसाध्यता ज्ञानाभावेनैव प्रवृत्तिर्भवतु, कृतिसाध्यत्वं विध्यर्थः न भवतु इति प्रश्नः भवितुम् अर्हति। अस्तु, कृतिसाध्यत्वमपि विध्यर्थः न भवतु, बलवदनिष्ठ अनुबन्धित्वमपि विध्यर्थः न भवतु इति चेत् तथा नास्ति। तत्र अयोग्यता निश्चय अभावः शाब्दबोधं प्रति कारणम् इति नवीनमतस्य खण्डन प्रसंगे योग्यता ज्ञानमेव शाब्दबोधं प्रति कारणम् इति तिसृभिः युक्तिभिः दिनकरीये प्रतिपादनं कृतमस्ति। अत्र विस्तरभयेन नोच्यते। सा युक्तिः अत्रापि योजनीया, सा युक्तिः अत्रापि योजनीया। एवञ्च कृतिसाध्यता ज्ञानं प्रवर्तकं, बलवदनिष्ठ अनुबन्धित्व ज्ञानमेव प्रवर्तकं, कृत्यसाध्यता ज्ञानाभावः कारणमिति पक्षः, बलवदनिष्ठ अनुबन्धित्व ज्ञानाभावः कारणमिति पक्षो वा न स्वीकर्तव्यः इति। एवञ्च नैयायिकमतस्य सामान्य परिचयः कृतः। अत्र प्राभाकराः विद्यार्थविषये किं वदन्ति इति पश्यामः। प्राभाकराः अतिशयितां काञ्चन रीतिम् अवलम्बन्ते। तेषां पक्षे कार्यं विध्यर्थः इति स्वीक्रियते। कार्यत्वेन रूपेण अपूर्वं विध्यर्थः इति प्राभाकरमतम्। प्राभाकरमते वेदवाक्यानामेव साक्षात् प्रामाण्यं, लौकिकवाक्यानां तु वक्तृज्ञान अनुमानद्वारा अर्थप्रतिपादकत्वं स्वीक्रियते। ते हि एवं निरूपयन्ति विध्यर्थं यजेत स्वर्गकामः इत्यत्र यजिधातोः यागः अर्थः विधिप्रत्ययस्य कार्यम् अर्थः। कार्यं नाम कृतिसाध्यं प्रधानं यत् तत्कार्यम् अभिधीयते इति उक्तरीत्या कृतिसाध्यम् अथ च कृतेः उद्देश्यं कार्यं भवति। तच्च अपूर्वमेव। तच्च अपूर्वम् अपूर्वत्वेन विध्यर्थो न कार्यत्वेन विध्यर्थः। कुतः? अपूर्वत्वेन रूपेण अपूर्वे शक्तिग्रहः न भवति। अपूर्वत्वादेव। किं नाम अपूर्वत्वं? प्रकृतवाक्यार्थज्ञान भिन्नेन अग्राह्यत्वं। यजेत स्वर्गकामः इत्यत्र अपूर्वं कार्यत्वेन रूपेण विध्यर्थः। इदञ्च अपूर्वं प्रकृत वाक्यार्थज्ञानात् पूर्वं न गृहीतं भवति। प्रकृतवाक्यार्थज्ञानात् पूर्वम् इदम् अपूर्वं न गृहीतं भवति। अतः इदम् अपूर्वं भवति। तत्र तेषां प्रक्रिया किञ्चित् उच्यते। यजेत स्वर्गकामः इत्यस्ति। यजि धातोः यागः अर्थः। कृतिसाध्यत्ववत् इति विध्यर्थः। तत्र यागः कृतिसाध्यः इति बोधः भवेत्।
परन्तु कृतिसाध्यत्वस्य यागे अन्वयः वक्तव्यश्चेत् अन्वयप्रयोजकः धर्मः यागे अस्ति वा इति द्रष्टव्यम्। यागस्तु आशुतरविनाशी कालान्तरभावी स्वर्गं प्रति यागः साधनं न भवति। नाम कृतिसाध्यत्वम् इष्टसाधने एव भवति। कृतिसाध्यत्वं कस्य भवति? इष्टसाधनस्य भवति। मया पूर्वे उक्तं कृतिसाध्यत्वं नाम केवलं कृतिजन्यत्वं न, भविष्यत्वसहितः कश्चन धर्मः सः। यथा निमित्तात् कर्मयोगे इति सूत्रे निमित्तात् कर्मयोगे इति सूत्रे उच्यते चर्मणि द्वीपिनं हन्ति इत्यत्र चर्मणः द्वीपि संबन्धः शब्दात् न प्रतीयते चेदपि वस्तुतः अपेक्षितः। तद्वत् कृतिसाध्यत्वम् इत्यत्र कृतिजन्यत्वमात्रं न विवक्षितं, भविष्यत्वादिकम् अपि तत्र विवक्षितं वर्तते। एवञ्च प्रकृते कृतिसाध्यत्वस्य यागे अन्वयः वक्तव्यश्चेत् अन्वयप्रयोजकधर्मः इष्टसाधनत्वं। कथं? स्वर्गकामाख्यनियोज्यः अन्यथा न प्रवर्तते। स्वर्गकामाख्यनियोज्य नियोज्यस्य अन्वयः अत्र वक्तव्यः। कथं? स्वर्गकामाख्यनियोज्य कृतिसाध्यत्वं तत्र अन्वेति चेत् स्वर्गसाधनत्वं तत्र अन्वयप्रयोजकधर्मः। घटेन जलमाहर इत्यत्र अन्वयप्रयोजकधर्मः सच्छिद्रेण घटेन जलाहरणं न भवति इति कृत्वा निच्छिद्रघटत्वम्। तद्वत् अत्र इष्टसाधनत्वम् अन्वयप्रयोजकधर्मः, स च धर्मः यागे नास्ति आशुतरविनाशित्वात्। अतः अन्वयप्रयोजकधर्मवत्वेन कृतिसाध्यम् अपूर्वं स्वीक्रियते। यागविषयककृतिसाध्यम् इत्यर्थः। एवञ्च यागविषयकं कृतिसाध्यं कृतिसाध्यत्वस्य आश्रयः। कृतिसाध्यत्वस्य आश्रयः अपूर्वमेव तत्र विवक्ष्यते। लोके तु गच्छेत् तिष्ठेत् इत्यादौ लक्षणया कार्यत्वमर्थः तच्च कार्यत्वं धात्वर्थे अन्वेति। अथवा लोके अपि कार्यत्वेन रूपेण कार्यमर्थः इत्यपि पक्षः अस्ति तेषां। परन्तु कार्यत्वेन रूपेण अपूर्वे शक्तिः वैदिकलिङ्गस्थले गृह्यते इति तेषाम् आशयः। इदं प्राभाकरमतम्। अस्य मतस्य परिष्कारः वर्तते। तस्मिन् परिष्कारे तावत् कार्यत्वेपि शक्तिः स्वीक्रियते लोकवाक्यानुरोधेन। अस्माभिरुक्तं प्राचीनं प्राभाकरमतम्। एवञ्च प्राभाकरमते अपूर्वं विध्यर्थः इति स्वीक्रियते। इष्टसाधनत्वादिकं विध्यर्थः तेषां मते नास्ति। अपूर्वं कार्यम् इति कृत्वा एव तदर्थं सः यागादिकं करोति इति तेषां तत्र उपपादनप्रक्रिया वर्तते। एवञ्च विध्यर्थविषये न्यायसुधाकाराणां मतं, पार्थसारथिमिश्राणां मतं, मण्डनमिश्राणां
मतम् आचार्याणाम् उदयनाचार्याणां मतं वैयाकरणानां मतं नैयायिकेषु गङ्गेश्वरोपाध्यायानां मतं तथा प्राभाकराणां मतञ्च अस्माभिः अनुदितम्। अन्ये च तत्र मतविशेषाः सन्ति श्रीकराचार्य प्रभृतीनां, परन्तु प्रसिद्धानि एतान्येव मतानि प्रवर्तकज्ञानविषयः विधिः इत्येव सर्वेषाम् अभिमतम्। तथा च विध्यर्थनिरूपणं संक्षेपेण अस्माभिः उपपादितम्। श्वः पुनः पश्यामः। नमस्कारः।